सरस्वतीं दिवं जक्षदिवं ऋभुवनिवं माहिगोसे विश्वस्मै प्राणाय पानाय व्यानाय उदानाय प्रतिष्ठायै चरित्राय सुवर्चस्वाभिपातुमस्या स्वस्त्याच्छतिका छन्दमेन दया देवदयाङ्गिरस्वध्रुवेसि सहस्रस्य प्रमासि सहस्रस्य प्रतिमासि सहस्रस्योन्मासि सहस्रोऽसि सहस्राय हरि ओं नमसे रुद्रमन्यव उतोदरिकवे नमः बाहुव्यामुदते नमः राधे रुद्रशिवा धनुरघोरा पापकाशिनी दयान सन्माशन्दमया गिरिशन्दाभिचाकशी गिरिजामि पुङ्गिरिशन्दहस्ते विवर्गस्तवे शिवाङ्गिरिजतां गुरुमाहि गुरुश्री गुरुगं जगत् शिवेन वचसात्मा गिरिशाच्छात्पदामसि तथा नः सर्वं जगदयक्ष्मगो सुमना असत अध्यवोचदधिमता प्रथमो दैत्यो विषक अहिंस सर्वाञ्जं भयं सर्वाश्च जातु धान्यो धराशिः परासुर असौजस्ताम्रो अरुण उदभ्रुः सुमङ्गलः जे चैनगुरुः अभितो दिक्षुश्रिताः सहस्रशो वैखागुहेड इमरे असौजो वस्त्रपतिनीलग्रीवो विलोहितः उदैनं गोपा अदृशन् उदहार्जः सदृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथोजे अस्य सर्वानो अन्तेभ्यो करन्नमः प्रमुञ्चधन्वनस्वमुभयो राज्ञोर्जं राष्ट्रते हस्तैकवः परादा भगवोपविजन्तनुः कपतिनो विशल्यो मानवाङ्गुल अनेशन्नस्य जातिकव आपुरस्य निकङ्गति जाते हेतुर्मेतुषमस्ते बभूवते धनु तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा परिते तन्वनो हेतिरस्मान् मृणतु विश्वतः अथो जयपुलिस्तवारे अस्मन्यते हितम् अवदत्य धनुष्वगो सहस्राक्षशते कृते निशीर्षल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नाददाय दृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महान्तमुदमानो अर्भकं मानौषन्तमुदमानो क्षिरं मानोपदेः विदरं मोदमादरं मानः प्रियास्तन्वोर्द्रदीर्घ मानस्तो केतनये मान आयुधिमानो गोपुमानो अश्वे पुरीर्घ मानो धीरान्द्रुतभामिनोपदीरे हविमन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पदये नमो नमो वृषेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः शपिञ्जराय विकीमते पथीनां पदये नमो नमो हरिकेशायोपवीतिने पुषाणां पदये नमो नमो बभ्रुषाय व्याधिनेन्नानां पदये नमो नमो भवस्य हेते जगतां पदये नमो नमो रुद्राय तदायिने क्षेत्राणां पदये नमो नमः श्रुताय हन्ते वनानां पदये नमो नमो रोहिताय सपदये वृक्षाणां पदये नमो नमो भुवन्तये पारिवसिताय खलीनां पदये नमो नमो मन्त्रिणे वाणिजाय वृक्षाणां पदये नमो नमः उचैर्घोकाय क्रन्दयते पतीनां पदये नमो नमः कृष्णाय दया धावते सत्वनां पदये नमो नमः सहमानाय निव्याधिनः व्याधिनीनां पदये नमो नमो निगर्गिणे गकुभाय स्तेनानां पदये नमो नमो निचेरवे परिचराय रण्यानां पदये नमो नमो पञ्चते परिवञ्चते सायूनां पदये नमो नमो निगङ्गिन इगुलिमते तस्कराणां पदये नमो नमः श्रीकारिभ्यो जिगाकुशभ्यो कृष्णतां पदये नमो नमो शिवभ्यो नक्तञ्चरभ्यो विग्रेन्दानां पदये नमः नमो उष्णीभिने गिरिशराय गुरुञ्जानां पदये नमो नमः कुलभ्यो धन्वाय वृषभो नमो नमः धन्वानेभ्यः प्रतिदधाने वृषभो नमो नमः आयच्छभ्यो च वृषभो नमो नमो विसृजभ्यो विद्रवृषभो नमो नमः भवद्भ्यो जागृतृषभो नमो नमः शयानेभ्यः आसीने वृषभो नमो नमः तिष्ठभ्यो धावद्वृषभो नमो नमः सभाभ्यः सभापति वृषभो नमो नमो श्वेभ्यो श्वपति वृषभो नमो नमः आभ्याभिनीभ्यो विविध्यन्ति वृषभो नमो नमः उगनाभ्यस्मृग्महदि वृषभो नमो नमो गणेभ्यो गणपति वृषभो नमो नमो भ्रातेभ्यो भ्रातपति वृषभो नमो नमो वृषेभ्यो वृषपति वृषभो नमो नमो विरूपेभ्यो विश्वरूपे वृषभो नमो नमः सेनाभ्यः सेनानि वृषभो नमो नमो रतिभ्यो रथे वृषभो नमो नमः क्षत्रे
षड्याः सङ्ग्रहीतृक्षो नमो नमो नमः श्वभ्यो मृगभ्यश्च नमो नमः श्वभ्यः श्वपतिभ्यश्च नमो भवाय च रुद्राय च नमः शिवाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपतिने च कृतकेशाय च नमः सहस्राक्षाय च चन्द्रब्रह्मणे च नमो केशयाय च श्रीविशाय च नमो नीलुष्माय च धूमदे च नमो रसाय च पावनाय च नमो देहदे च परिगीयसे च नमो वृद्धाय च सर्वे च नमो य च प्रथमाय च नमः शवे चाधिराय च नमः शीघ्राय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च प्रजाय च नमो मध्यमाय च प्रलभाय च नमो जघन्याय च वृद्ध्याय च नमः सोभ्याय च प्रतिसज्याय च नमो राम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वज्याय च कल्याय च नमो वन्याय रक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः शुभेनाय च सुरताय च नमः शूराय च वभेदिने च नमो बिल्विने च कवचिने च नमो गर्विने च वरुधिने च नमः सुताय च सुदसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो दृष्णवे च प्रवेशाय च नमो निगङ्गिने च कुधिमते च नमस्तीक्ष्णे कवेशाय दिने च नमः स्वायुधाय च सुधन्वने च नमः सुत्याय च पर्याय च नमः काट्याय च नीव्याय च नमः तुल्याय च सरस्याय च नमो नारेयाय च वैशन्दाय च नमः धूम्याय च मृत्याय च नमो भीद्याय च तप्याय च नमो मेघ्याय च विद्याय च नमो पर्याय च नमो काट्याय च रेम्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्कवे च पशुपतये च नमः कुलाय च भीमाय च नमो ग्रेवदाय च दूरेवदाय च नमो हन्त्रे च हनीरसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवधराय च नमः वाज्याय च नमः प्रतरणाय चोत्तरणाय च नमः स्तीर्याय च कुल्याय च नमः शव्याय च वेन्याय च नमः शिवज्ञाय च प्रवाश्याय च नमः तिघोषिराय च शयनाय च नमः कपदिने च पुरस्तये च नमः हिरण्याय च प्रबध्याय च नमो प्रजाय च गोष्ठाय च नमस्तव्याय च केशाय च नमो हृदयाय च विवेक्याय च नमः काट्याय च वरेष्ठाय च नमः शुक्ल्याय च हरिद्याय च नमः पातुसव्याय च रजस्याय च नमो लोक्याय च लभ्याय च नमः उर्व्याय च सूर्याय च नमः वर्णाय च वर्णशलाय च नमः धूरमानाय च अभिमते च नमः आर्गिदते च प्रगिदते च नमः इकुरज्योतिर्गुरुदेशो नमो तिरिकेभ्यो देवानाग्नेभ्यो नमो विचिन्मतेभ्यो नमो विचिनतेभ्यो नमः निरतेभ्यः व्यापे अन्धसुभरे दरिद्रनीललोहित आसां प्रजानामेकां वशूनां नाभिर्मारोङ्गोचनः किञ्चनाममतो इमारुदाय तवसे कपर्दिने क्षयद्वीराय प्रबलामहेमति तथा शमसदेवते चतुर्पदे विश्वं कृष्णङ्ग्रामे अस्मिन्ननातुरं जाते रुद्रशिवा तनुः शिवा विश्वाः भेकजी शिवा भेकजी दयानो मृडजीवसे परिणो रुदस्य हेतुर्वृणक्तु परिप्रेकस्य दुर्मतिरगायो अवसिरामगवद्यसनुपमीढ्वशोकाय तनयाय मृडमीरुषम शिवतम शिवो नः सुमना भव कर्मे वृक्षायुधन्यदाय कृतिं वसान आचर पिनाकं विभ्रदागहि विगेन्द्रमिलोहित नमस्ते अस्तु भगवान् नास्ते सहस्रगृहे तयोन्यमस्मन्निव बन्धुता सहस्राणि सहस्रशोभाभोस्तव हेतयः तासामीशानो भगवः प्राचीना मुखाकृति असङ्ख्याता सहस्राणि चेरुरा अधिभूम्यां एकाकुसहस्रयोजने वदन्वानि धर्मसि तस्मिन् महत्यर्णवेन्द्रविषे भवा अधीतेकाकुसहस्रयोजने वने वदन्वानि धर्मसि जे भूतानामधिपतयो विशिखासः कपतिनः एकाकुसहस्रयोजने वदन्वानि धर्मसि जे पथामपयर्षय ऐरवृता आयुधा
सहस्रयोजने वदन्वानि धर्मसि जे तीर्थानि प्रचरन्ति श्रेकास्तानि भङ्गिनः ते सहस्रयोजने वदन्वानि धर्मसि जन्मे कुटिविद्यन्ति मात्रे कुटिपतो जनान्नो ते सहस्रयोजने वदन्तानि धर्मसि जयेतावन्दश भूयाकुशलिशोर्गाभिरस्थिरे ते सहस्रयोजने वदन्वानि धर्मसि नमोऽस्तु तेभ्यो जे दिविजे काम्बरे कविभवः तेभ्यो दश प्राचीय दश दक्षिणा दश प्रतीचीय दशोदीचीय दशोर्ध्वाः तेभ्यो नमो अस्तु तेभ्यो नमो अस्तु तेनो बन्धु तेनो मृडयन्तु ते जन्मिमोजशनोद्वेष्टिनमेकान्यं वेदमः नमोऽस्तु तेभ्यो जे पृथिव्याञ्जे कामन्नमिकवः तेभ्यो दश प्राचीय दश दक्षिणा दश प्रतीचीय दशोदीचीय दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो बन्धु तेनो मृडयन्तु ते जन्मिमोजशनोद्वेष्टिनमेकान्यं हरि ओम अस्मन्नूर्जं प्रपदे श्रियानामद्य ओगदिभ्यो फलस्वदिभ्यो अधिसंवृतं वयः धन्न इकमूर्जं दत्तमरुतः सगुरराना अश्मौस्ते क्षुन्मयित ऊर्जं विमस्तन्ते शुभृच्छतु इमामे अग्निष्टकादे नमः सन्त्रेका च दश च शतं च सहस्रं च चायुतं च नियुतं च प्रयुतं च अर्बुदं च न्यर्बुदं च समुद्रशमयं च दशपरार्धश्चैधामे अग्निष्टकादे नमः सन्मुद्रामुग्निल्लोके ऋतमस्तरिता ऋतरिष्ठास्तरिता ऋतश्रुतो मधुश्रुतो विराजो नाम कामदुगा क्षीयमानाः समुद्रस्य पावकयाग्ने परिव्ययामसि पावको अस्मभ्यग्नो शिवो भव हिमसराजरायुनाग्ने परिव्ययामसि पावको अस्मभ्यग्नो शिवो भव उपन्मन्नुपवेदसे वदरनदीपाग्ने वितमपामसि मण्डूकिताभिरागैसे मन्नो यजं पावकवर्णको शिवं कृति अपामिदन्ययनको समुद्रस्य निवेशनम् अन्यांस्ते अस्मत्बन्धुहेतयः पावको अस्मभ्यग्नो शिवो भव अग्ने पावकरोचिषा मन्त्रया देव शिवया आदेवान् क्षिज सनः पावकदीदिवोऽग्ने देवावः वैद्यगो हरिशनः पावकया निश्चितयन्त्याभिर्वाक्षा मन्त्रुचौकसो न भानुना पूर्वन्नया मन्ये दशस्य नूरन आयो ऋणेन तद्विकानो अजलः नमस्ते हरसे शोचिके नमस्ते असचिके अन्यांस्ते अस्मत्बन्धुहेतयः पावको अस्मभ्यग्नो शिवो भव नृकदेभ्येड् सुखदेभ्येड् वरैकदेभ्येड् वनसदेभ्येड् सविदेभ्येड् जे देवा देवानां जनीयानाकुसंवत्सरी नमुपभागमासते अहुदातो हरिभोजते अस्मिन् स्वयं दिवन्तु मधुनो घृतस्य जे देवा देवे परिदेव समायन्ते ब्रह्मणः पुर एतारो अस्य जेभ्यो न हृदे भवते धाम किञ्चन न ते दिवो न पृथिव्या अधिष्णुः प्राणदा अपानदा व्यानदा प्रचोदा परिबोधाः अन्यांस्ते अस्मत्बन्धुहेतयः पावको अस्मभ्यग्नो शिवो भव अग्निष्टिमेन शोचिकाजा सर्विश्वन्यत्रिणम् अग्निर्नोपनते रयिम् ज इमा विश्वा भुवनानि जुग्भद्रकिरे होतान्यसीदपितानः स आशिकाद्रविणमिक्षमानः प्रथमक्षतवराम् आविवेश किपुस्विदासीदरिष्ठानमारम्भनं गतमस्विकथासीद जतो भूमिं जनयन् विश्वकर्मा विद्यामूर्णोन्महिना विश्वचक्षः विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्मात् सम्भाव्यान्नमति सम्पदत्रयद्यावा भूमि जनयन् देव एकः विदुष्विद्वनन्द उषवृक्ष आसजतोद्यावा पृथिवी निष्ठदक्षो मनीखिनो मनसा पृच्छते दूतद्यतिष्ठद्भुवनानि धारयन् जाते धामानि परमानि जावमाजा मर्यमा विश्वकर्मन्नुदेव शिक्षा सखिभ्यो
हविस्वदापः स्वयं जलस्वतन्वं विधानः विश्वकर्मन् हविकाव्वा विधानः स्वयं जलस्वपृथिवीमुदयम् उषन्वन्ने अभितः सपत्ना इहास्माकं मघवा सूरिरस्त्ववाचस्पतिं विश्वकर्मा नमोदये मनोजुवं वाजे अद्याहुवेम सनो विश्वानि हवनानि जोग विश्वशम्भूरवसे साधुकर्मा विश्वकर्मन् हविकाप्रधनेन त्राता रवीन्द्रमग्रिणो रवद्यम् तस्मै द्विषः समनवन्तपूर्तिरयं पुरोभिहव्यो तथा सदा चक्षुषः पिता मनसा हि धीरो ऋतमेने अजनन्नं नमामि तदेदन्ता अतलेहन्त पूर्व आदित्या पृथिवी अप्रथेताम् विश्वकर्मा शिवना आदिहाय धाता विधाता परमोदसन्द्रिक देकामिष्टानि समिकामदन्ति तथा सप्तऋषीं वर एकमाहु जो नः पिता जनिता जो विधाता धामानि वेद भुवनानि विश्वा जो देवानान्नामधा एक एव दगु सम्प्रश्नं भुवना चन्द्यन्यात आयतन् तत्र विनगु समस्मारिकयः पूर्ते जनितारो न भूना असुर्ते सुर्ते रजसि निगते भूतानि समग्रन्वन्निमानि परो दिवा पर एना पृथिव्या परो देवे वीरसुरैर्जलश्री कर्कुस्विगर्भं प्रथमं तत्र आपो तत्र देवा समवश्यन्त पूर्वे तमिद्गर्भं प्रथमं तत्र आपो तत्र देवा समगच्छन्त विश्वे अजस्य नाभावति कमर्पितं यस्मिन् विश्वानि भुवनानि तस्तु नतं विधात ज इमा जजानान्यत्युमा कमन्तरं बभूव निहारेण प्रावृता जव्याजा सुद्रे बौद्धजा सश्चरन्ति विश्वकर्माश्च जनिष्ठदेव आदिग्रन्थको अभवद्वितीया तृतीयः पिता जनितौ गदेनाम पाङ्गर्भं व्यदधात् कुरुद्रा आशो शिशानोऽभ्यगभो न भीमो घनाघनः क्षोभनशर्कनीनाम सङ्ग्रन्दनो निविघ एकवीरः शतघोषेण अजयसाकमिन्द्रः सङ्ग्रन्दनेना निविघेन विष्णुना विप्रारेण दुष्यमनेन विष्णुना तदिन्द्रेण जयत तत्सध्वञ्जुधो नरैवस्तेन कृष्णा सैवस्तैः सनिगम्य विर्वशे सकुदृता सयुध इन्द्रो गणेन सघोषजत् सोमभावावशद्युरधन्वा प्रतीता विरस्ता बृहत्पदे परिधीया रथेन रक्षोहामित्राः अपवादमानः प्रभञ्जन् सेनाः प्रमृणो जुदाजयन्नस्माकमेद्यपिता रथानां बलविद्याय सविरः ब्रवीरः सहस्रान्वाजी सहमानव्रः अभिवीरो अभिसन्वासहो जाजैत्रमिन्द्ररथमादिष्ठ गोविद गोत्रविदं गोविदं प्रजवाहं जयन्तमज्वक्रमृणन्तं मोजसा इमकुं सजाता अनुवीरयध्वमिन्द्रकुं सखायो अनुसद्गुरवमम् अभिगोत्राणि सहसा गाहमानोदयोद्वीरः सदमन्युरिन्द्रः विश्ववनः कृतनागाढयोऽस्माककुसेना अवधुप्रयसु इन्द्र आसन्नेता बृहस्पतिदक्षिणाज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्मग्रह्म इन्द्रस्य कृष्णो वरुणस्य राज्ञ आदित्यानां मरुताकुशदं ब्रह्म महामनसां भुवनशवानाङ्गो गो देवानां जयतामुदस्ताद उद्धरिकयमघवन्नायुधान्युसर्वनां मामकानां मनाग्मुसि उद्रहन् वाजिनां निवृतानां जयतां चन्तु गोखाः अस्माकमिन्द्रः समृते कुलजे अस्माकं जायिकवस्था जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मात् कुलेवा अवता भवेयुः अमीकाञ्चितं प्रतिलोभयन्ति रेहानाङ्गान्यपे परे अभिप्रेहितुशोकैरन्ध्रेणामित्रास्तमसा सचन्दम् अवसृष्टा पदापदशलभे ब्रह्मसघोषिते गच्छामित्रान् प्रपद्य स्वमामीकाङ्कञ्चनोक्षिकाः प्रेता जयता नर इन्द्रो वा शर्मयक्षतो ग्रावः सन्तु बाहवो नागृह्या यथा सद असौजा सेना मरुतः परे कामभेति न ओजसा स्पन्दमाना
ताङ्गुहत तमसा पव्रते न जथामि अन्यो अन्यन्नजानन् तत्र बाणाः सम्पतन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरदितिः शर्मर्च्छतु विश्वाः शर्मर्च्छतु कर्माणि ते कर्मणाच्छादयामि सोमस्पादाचामृतेनानुवस्ताम् पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्तानुदेवा मदन्तु उदेनमुत्तरान्नयाग्ने घृतेनाहुत रायस्पोकेन सकृसृज प्रजया च बहुं कृति इन्द्रेमं प्रतरान्नय सजाता नाम सर्वशे समेनं प्रचसा त्रिज देवानां भागदा असतस्य कुर्मो गृहे हविस्तमगे प्रदयात्वं तस्मै देवा अधिब्रह्मन्नयं च ब्रह्मणस्पतिः उदित्वा विश्वे देवा अग्निर्वदन्तु चितिभिः स नो भव शिवस्पृक्तु सुप्रतीको विभावसु पञ्चदिशो देवीर्जन्मवन्तु देवीरपामतिं दुर्मतिं बाधमानाः राजस्भोगेन द्रवतिमा भजन्ति राजस्भोगे अधियज्ञो अस्तात् समिते अग्नावधिमा महान उक्तपत ईड्यो गृहीतः तत्तं धर्मं परिवेक्षाय सन्तोर्जाजन्यमयनन्द देवा त्रैव्याय तत्रे जोष्टे देवश्रीः श्रीमनाः सतपयाः परिवेश देवार्त्यमायन् देवा देवेभ्यो अध्वर्जन्तो अस्तु वीतगु हविः शमितगु शमिता जजध्यैतुरीयो जन्यो जत्रहव्यमेति ततोपाका आशिको नो जुकन्दम् सूर्यरश्मिरे हरिकेशः पुरस्तात् सविता ज्योतिरुदया परब्रह्म तस्य मुखा प्रसदे जाति विद्वान् सम्पश्यन् विश्वा भुवनानि गोपाः विमान एकदिवो मध्य आस्त आप विमान रोदसी अंतरिक्षं सप्तिश्वाचिरविजते हृताचिरन्दरा पूर्वम परञ्चकेतुं मुक्षा समुद्रो अरुणः सुपर्णः पूर्वस्य जोनिं वितुरा विवेश मध्ये दिवो निहितः कृषिरस्माद्विचक्रमे रजसस्वाद्यन्तौ इन्द्रं विश्वा अवीरजन् सौरजज संगिरः रथितमकुरथीनां वाजानाकुसत्पतिं देवहुर्जन्य आचपक्ष सुम्नहुर्जन्य आचपक्ष दक्षिणदेवो देवाौ आचपक्ष वाजस्य माप्रसव उत्ग्राभेन जगभीत अधासवत्नानीन्द्रो मे निग्राभेन ददानोपका उग्राभञ्च निग्राभञ्च ब्रह्मदेव अगीर्दन्न अधासवत्नानीन्द्राग्नि मे विकोचेनान्यस्य तम् क्रमद्वमग्निनानागमुख्यगोऽस्ते कुपिव्रतः जीवस्पृष्टगुस्वर्गत्वा मिश्रादेव विराध्वम् प्राचीमनुप्रदिशं मे विद्वानग्नेरग्ने पुरो अग्निर्भवे विश्वा आशा दीप्यानो विभाष्योर्जन्नो मे हृपदे चतुर्पदे पृथिव्या अहमुदन्तरिक्षमारुहमन्तरिक्षात् दिवमारुहम् दिवो नाकस्य पृष्ठात् स्वज्योतिरकामहम् स्वचन्तो नापेक्षन्त आद्यात् गुरो हन्तिरोदसी च व्यञ्जे विश्वतो धारको सुविद्वाग्गुसोऽप्यते निरे अग्ने प्रेहि प्रथमो देवयतान् चक्षुर्देवानामुतमत्यानाम् इयक्षमाना भृगुभिः सजोखाः स्वजन्तु जजमानाः स्वस्ति नक्तोखासा समनसा विरूपे धापयेते शिशुमे गग्गो समीचेत्या वाक्षामार्ग्मो अन्तर्विभाति देवा अग्निं धारयन् प्रविनोदाः वशे सहस्राक्षशतमूर्धन् शतन्ते प्राणाः सहस्रं व्यानाः बभूसहस्रस्वराय ईशिके तस्मै तेद्भिरे मपाचाय स्वाहा सुपर्णोऽसि गरुत्मां वृषे पृथिव्याः सीदो भासान्तरिक्षमावृण ज्योतिषा दिवमुत्तपान तेजसा दिशा उद्रेगुः आजुभानः सुप्रदीकः पुरस्तादग्ने स्वञ्चोनिमासीदसाधुया अस्मिन् सदस्ते अद्युतरस्मिन् विश्वे देव व्रजमानस्य सीदतोदाघुसवितुर्वरेण्यस्य चित्रामाहं वृणे सुमतिं विश्वजन्यां रामस्य कन्वो अधुहत्रवीनाग्गुसहस्रधारां वयसा महीं विधेमते परमे चन्द्रन्नग्ने विधेमस्तोमैरवरे सदस्ते यस्माद्योने रुदारिधा जजेतं मृत्वे हविगुखिजुहुरे समिधे प्रेब्धो अग्ने दीदिः पुरो नो जसया सूर्म्या जविष्ठ
वाग्कुशस्वन्त उपयन्ति वाचाः अग्ने तमज्याश्वन्नस्तोमैः क्रतुन्न भद्रकु हृदिस्पृशम् हृद्यामात ओहैः चित्तिञ्जुहोमि मनसा हृदेन यथा देवा इहागमन्तीति होत्रा ऋता वृथा पद्ये विश्वस्य भूमनो जुहोमि विश्वकर्मणे विश्वाः दाभ्यगुहवि सप्तदे अग्ने समिधाः सप्तजिह्वाः सप्त एकवयः सप्तधाम प्रियाणि सप्तहोत्राः सप्तधात्वा यजन्ति सप्तयोनिः प्रणस्वहृदेन स्वाहा शुरज्योतिष चित्रज्योतिष सत्यज्योतिष ज्योतिर्मानुष शुरशरितमाष्टाद्यगुहाः ईरें चान्यात्रें च सद्रें च प्रतिसद्रें च मिदश्च संमिदश्च सर्वदा प्रेतश्च सत्यश्च ध्रुवश्च धनुनश्च भर्ता च विधारयः प्रेतजिच्च सत्यजिच्च सेनजिच्च सुखेन च अन्तिमित्रश्च दूरे अमित्रश्च गणाः ईदृक्षा स एता दृक्षा स ऊर्ध्वः सदृक्षा सः प्रतिसदृक्षा स एतन् मिदास च संमिदासो नो अद्य सभरसो मरुतो जज्ञे अस्मिन् स्वतवांश्च प्रघासी च सान्तपनश्च गृहमेधी च पीडी च शाकी चोच्चे इन्द्रं दैवीर्दिशो मरुतो नुवर्मानो भवन्यथेन्द्रं दैवीर्दिशो मरुतो नुवर्मानो भवन्नो एवमिमं यजमानं दैवीश्च विशो मानुतीष्टानुवर्मानो भवन्तु इमकुस्तनमूर्जस्वन्तन्धया पाङ्गवीनमग्ने शरीरस्य मध्ये उत्सञ्जुकस्वमधुमन्तमर्भन् समुद्रियग्नु सदनमाविशस्व घृतं निमिषे घृतमस्य जो निर्घृते श्रितो घृतं नवस्य धाम अनुपदमावहमादय स्वस्वाहा घृतं मृगपक्षिहव्यं समुद्राधुवर्ण्यं मधुमा उदारधुपाग्कुशुना सममृतममा नट घृतस्य नाम गुजञ्जदस्य जिह्वा देवा अमृतस्य नाभिः भयं नाम प्रब्रवाना घृतस्यास्मिन् यज्ञे धारयामा नमोभिः उपधर्माश्रेण वचस्य आनन् चतुःश्रेङ्गोपमिद्गौर एतत् चत्वारि श्रेङ्गात्रयो अस्य पादाग्रे शीरे सप्तहस्तासो अस्य अधिरावतो वृकभूरो रविजिमहो देवो मध्याम् आविवेश विदाहितं परिमृगुषमानं गविदेवासो घृतमन्भविन्दन् इन्द्र एककुसुर्ज एकं जजानुभ्येनादेककुस्वदयामिष्टचक्षुः एता अरेकन्दिर्द्यात् समुद्राच्छतप्रलालि पुराणापचक्षे वेदस्य धारा अभिचाकशीमि हिरण्ययोपेतसो मध्य आसम्म सम्यक् स्रवन्ति सरितो नभेदा अन्तर्वेदा मनसा पूयमानाः एते अरेकन्द्युर्मयो वेदस्य मृगा इव क्षिपनो रीखमानाः सिन्धोरिकवनाध्वनेषु गणासोपात प्रमियः पलयन्ति जपाः वेदस्य धारा अरुको न भाजे काष्ठा बिन्दस्नुर्विभिः बिन्वमानः अभिप्लवन्त समने वजोखाः कल्याण्यः स्मयमानासो अमिम् वेदस्य धाराः समिधो न सन्तता जुघानो हर्यति जातवेदाः कन्या इव वहतु मे तवा उपञ्चञ्चाना अभिचाकशीमे तत्र सोमः सूयते तत्र यज्ञो वेदस्य धारा अभितत्पवन्ते अभ्यरेकदसुचुतिं गव्यमाजिमस्मासु भद्राद्रविणानि दत्तम् इमं यज्ञन्नयत देवतानो घृतस्य धारा मधुमत्पवन्ते धामन्ते विश्वं भुवनमधिष्ठितमन्तः समुद्रे यद्वरायुगे अपामनीके समिते च आवृतस्तमश्याम मधुमन्दन्त ऊर्मिम् हरि ॐ भाजशमे प्रसवशमे प्रयदिशमे प्रसिदिशमे धीदिशमे प्रदुशमे स्मरशमे श्लोकशमे श्रवशमे श्रुतिशमे ज्योतिशमे स्वशमे रमे नगपन्तम् प्राणशमे पानशमे व्यानशमे सुशमे चित्तञ्चम आधीतञ्चमे पाश्चमे मनश्चमे चक्षुषमे श्रोत्रञ्चमे दशशमे बलञ्चमे गते नगपन्तम् ओजश्चमे सहश्चम आत्मा च मे तनुश्चमे शर्म च मे वर्म च मेऽङ्गानि च मे स्त्रीणि च मे परोमुखि च मे शरीराणि च म आयुष मे जरा च मे गते नगबन्धम् जैश्चम् च म आधिपत्यम् च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे क्षेमा च मे महिमा च मे गरिमा च मे प्रतिमा च मे परिमा च मे द्राघिमा च मे वृद्धं च मे प्रति च मे तन्ने नगबन्धम्
सत्यं च मे श्रद्धा च मे जगत् च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदः च मे जातं च मे जनिक्यमानं च मे सूक्तं च मे सुकृतं च मे जतेन गर्वन्तं मरितं च मे मृतं च मे यश्मं च मे नामयश्च मे जीवादिश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जतेन गर्वन्तं जन्ता च मे धता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च संवित् च मे ज्ञात्रं च मे सुश्च मे प्रसुश्च मे सीहं च मे जयश्च मे जतेन गर्वन्तं पंच मे वयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भयश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे यशश्च मे जतेन गर्वन्तं ऊर्च मे सुमृता च मे वयश्च मे रसश्च मे घृतं च मे मधु च मे सदिश मे सपीतिश मे गृहिश मे वृषिश मे जैत्रं च मौद्रियं च मे जतेन गर्वन्तं रयिश मे रायश्च मे वृषं च मे वृषिश मे विभुज मे प्रभुज मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे क्षितं च मे नं च मे क्षच मे जतेन गर्वन्तं वित्तं च मे भेद्यं च मे भूतं च मे भविक च मे सुरं च मे सुपथ्यं च वर्धं च वर्धिष मे कृतं च मे कृतिश मे मतिश मे सुमतिश मे जतेन गर्वन्तं प्रियश्च मे जवाश्च मे माघाश्च मे गिराश्च मे मृगाश्च मे कल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीमाराश्च मे गोधूमाश्च मे मसूराश्च मे जतेन गर्वन्तं अश्माश्च मे मृत्तिकाश्च मे गिरश्च मे प्रपदाश्च मे शिखदाश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे सीसं च मे त्रकुश मे जतेन गर्वन्तं अग्निशम आपश्च मे वीरुदशम ओगदयश्च मे कृष्णपक्षाश्च मे कृष्णपक्षाश्च मे ग्राम्याश्च मे वशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जतेन गर्वन्तं वसुज मे वसविश्च मे कर्म च मे शमिश्च मे वशम हेमशम इत्याश मे गदिश मे जतेन गर्वन्तं अग्निशम इन्द्रश्च मे सोमशम इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूका च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जतेन गर्वन्तं इन्द्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मरुदश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जतेन गर्वन्तं पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जतेन गर्वन्तं अग्निषु च मे रश्मिश्च मे दाभ्यश्च मे धीमनिश्च म उपागुषु च मे तचामश्च म इन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिपस्थानश्च मे शुकश्च मे मन्त्री च मे जतेन गर्वन्तं आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुपतीयाश्च मे निखकेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे वाग्देवतश्च मे हारियोजनश्च मे जतेन गर्वन्तं सृजश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे दिगवरे च मे भूतवृक्षच म आधवनीयश्च मे वेदिश्च मे बलिश्च मे वृतश्च मे स्वगाकारश्च मे जतेन गर्वन्तं अग्निश्च मे कर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे द्यौश्च मे कुलयः शवदयो दिशश्च मे जतेन गर्वन्तं वृतं च म ऋतवश्च मे तवश्च मे संवत्सरश्च मे होरात्रे पूर्वशीले बृहद्रदन्तरे च मे जतेन गर्वन्तं एकाश मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिः च म एकविंशतिः च मे त्रयोविंशतिः च मे त्रयोविंशतिः च मे पञ्चविंशतिः च मे पञ्चविंशतिः च मे सप्तविंशतिः च मे सप्तविंशतिः च मे नवविंशतिः च मे नवविंशतिः च म एकत्रिंशतिः च म एकत्रिंशतिः च मे त्रयोत्रिंशतिः च मे जतेन गर्वन्तं चतुर्दश च मे अष्टौ च मे अष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशतिः च मे विंशतिः च मे चतुर्विंशतिः च मे चतुर्विंशतिः च मे अष्टाविंशतिः च मे अष्टाविंशतिः च मे द्वात्रिंशतिः च मे द्वात्रिंशतिः च मे षट्त्रिंशतिः च मे षट्त्रिंशतिः च मे चत्वारिंशतिः च मे चत्वारिंशतिः च मे चतुश्चत्वारिंशतिः च मे चतुश्चत्वारिंशतिः च मे अष्टाचत्वारिंशतिः च मे
जनेन गबन्धं विश्वमे द्रवी च मे द्वितीयवाच्च मे द्वितीयौहि च मे पञ्चाविश्च मे पञ्चावीच मे दिवसश्च मे दिवसा च मे तृतीयवाच्च मे तृतीयौहि च मे जनेन गबन्धं वषटवाच्च मे वषटौहि च वक्षा च मे वशा च मे एकवश मे भेरश्च मे नृवांश्च मे धेनुश्च मे जनेन गबन्धं भाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा क्रतवे स्वाहा प्रसवे स्वाहा हृदये स्वाहा मुगाय स्वाहा मुगाय पैनकोशिनाय स्वाहा पिनकोशिना अन्ध्यायनाय स्वाहा अन्ध्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहा धिपतये स्वाहा प्रजापतये स्वाहा यन्ते लान्मित्राय दन्ताय जमन ऊर्जेत्वा पृष्ठेत्वा प्रजानां वाधियोयायो आयुधतेन गपदां प्राणो जतेन गपदां चक्षुजतेन गपदां कुशोत्रं जतेन गपदां भाग्यतेन गपदां मनो जतेन गपदां आत्मा जतेन गपदां ब्रह्मा जतेन गपदां क्षोत्र जतेन गपदां कुशल जतेन गपदां पृष्ठं जतेन गपदां जन्यो जतेन गपदां सोमश्चर्यजुष्ट इक्षसामज वेहचरतन्तरं च स्वदेवा अगन्मा प्रजा अभूम प्रजापतेः प्रजा अभूमभे स्वाहा वाजस्य अनुप्रसवे मातरं महीमदिनीं नाम वचसा करामहे तस्यामिदं विश्वं भुवनमाविवेश तस्यान्नो देवः सविता धर्मसा विगत विश्वे अद्यमनुतो विश्वभूते विश्वे भवन्वनया सविताः विश्वे नो देवा अवसागमन्तु विश्वमस्तु द्रविणं वाजो अस्मेद्वाजो नः सप्त प्रदिशशतस्रो वा परावतः वाजो नो विश्वैर्देवैर्धनसाता विहावतो वाजो नो अद्य प्रसुवादिदानं वाजो देवाः क्रतुभिः कल्पयाति वाजो हिमा सर्ववीरं च जान विश्वाः शापाजपतिर्जयेयं वाजः पुरस्तादुदमद्यतो नो वाजो देवान्हविखा प्रदयाति वाजो हिमा सर्ववीरं च तार सर्वाः शापाजपतिर्जयेयं सोहं वाजगुंसनेयमुने वयः पृथिव्यां वय ओगति भुवयो दिव्यान्तरिक्षे वयोधाः वयस्पतिः प्रदिशः सन्दुमशं देवस्य वा सवितुः प्रसवेश्विनोर्बाहुभ्यां कृष्णहस्ताभ्यां सरस्वते वाचो जन्तुजन्त्रेणाग्ने साम्राज्येन विकिञ्चा वीरता काव्यतधामान्यगन्धर्वस्तस्य उखदयोऽप्सरसो मुदो नाम सन इदं ब्रह्मक्षरं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा सगोहितो विश्वसां सूर्यो गन्धर्वस्तस्य मरीचयोऽप्सरस आयुवो नाम सन इदं ब्रह्मक्षरं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा सुपुम्नः सूर्यश्रीचन्द्रमा गन्धर्वस्तस्य नक्षत्राण्यप्सरसो भेगुरयो नाम सन इदं ब्रह्मक्षरं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा गिरो विश्वव्यचा पातु गन्धर्वस्तस्यापो अप्सरस ऊर्जो नाम सन इदं ब्रह्मक्षरं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा भुजोः सुवर्णो जन्यो गन्धर्वस्तस्य दक्षिणा अप्सरसस्तावा नाम सन इदं ब्रह्मक्षरं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा प्रजापतिर्विश्वकर्मा मनो गन्धर्वस्तस्य सामान्यप्सरस इष्टयो नाम सन इदं ब्रह्मक्षरं पातु तस्मै स्वाहा वार्ताभ्यः स्वाहा सनो भुवनस्य पते प्रजापते यस्य त उपनिग्रहायस्य वेदो अस्मै ब्रह्मणेऽस्मै क्षत्राय महिषं स्वाहा समुद्रोऽसि नभस्वानार्द्रदानुः शम्भुर्मयो भूरभिमा पाहि स्वाहा मारुतोऽसि मरुताङ्गणः शम्भुर्मयो भूरभिमा पाहि स्वाहा वस्युरसि वस्वान् शम्भुर्मयो भूरभिमा पाहि स्वाहा चास्ते अग्ने सूर्ये रुचो दिवमातन्वन्निरश्मिभिः ताभिर्नो अद्य सर्पाभिरुचे जनायनस्कृति जावो देवाः सूर्ये रुचो गोपश्वे पूजा रुचा इन्द्राग्निताभिः सर्पाभिरुचन्नो दत्तबृहस्पते रुचन्नो देहि ब्राह्मणे गुरुजगुरुराजसुरस्कृति रुचं विश्वे कुशूद्रे कुमयिने रुचा रुचं तद्वाजामि ब्रह्मणा वन्दमानस्तदा शास्ते दशमानो हविर्भिः अहेडमानो वरुणे भगवद्भिरुच
शक्नु समान आयुः प्रमोदीः स्वर्णघर्मः स्वाहा स्वर्णार्कः स्वाहा स्वर्णशुक्रः स्वाहा स्वर्णज्योतिः स्वाहा स्वर्णसूर्यः स्वाहा ऋजुरविषवसायदेव दिव्यम् सुवर्णं वयसा बृहन्तं तेन भयङ्गमेव प्रज्ञस्य पृष्ठपकुस्मो गृहाणा अधिनाकमुत्तमं इमौ ते पक्षावजनौ पतरिणौ चाभ्याग्गुरशाकुस्य पहकुस्य ताभ्यां वदेम सुकृता मुलोकञ्जत्रैकयो जगोः प्रथमजा पुराणाः इन्द्रचक्षाः शेन हृदावा हिरण्यपक्षः शकुरो भुरण्यो महान् सदस्ते ध्रुव आदिकतो नमस्ते अस्तु नाम हिकुंसीः दिवो मूर्धासि पृथिव्यानाभिदुर्गपामो खदीनां विश्वायुः शर्म सुप्रधा नमस्पथे विश्वस्य मूर्धन्नदिनिश्चिता समुद्रे ते हृदयमप्स्वायुरपो दत्तो दधिर्भिन्द जीवस्पर्जन्यादन्तरिक्षात् पृथिव्यास्ततो नो पृष्ट्याव इष्टो जन्यो मृगुविराशीर्ला वसुभिः तस्य न इष्टस्य प्रीतस्य द्रविणे आगमे इष्टो अग्निराहुतः पिबतु न इष्टगो हरिः स्वगेदं देवेभ्यो नमः जलाकूतात् समसुहृदो मनसो वा संहृतं चक्षुगो वा तदनुप्रेत सुकृता मुलोकञ्चत्रैकयो जगमुः प्रथमजाः पुराणाः एतग्नु सदसपरिते ददामि च मावहच्छेवधिञ्जातवेदा अन्वागन्धार्ण्यपद्रुवो अग्रतकुस्मजानीत परमेभ्यो मन्दा एतञ्जानाः परमेभ्यो मन्देवाः सदस्ताद्विदरूपमस्य जदा गच्छात्पतिभिर्देवया नैरिष्टा पूर्ते गणवाथा विरस्मै कृतस्वाग्ने प्रतिजागे रविष्टा पूर्ते सग्नु सृजेधामयं च अस्मिन् सदस्ये अद्युतरस्मिन् विश्वे देव यजमानश्चशीलध्वजेन कहसि सहस्रञ्जेनाग्ने सर्ववेदसम्मतेने मञ्जन्यो नयस्वर्देवे कुगन्धवे प्रस्तरेण परिधिना शुचाभ्येद्या च वरैकामे चे मञ्जन्यो नयस्वर्देवे कुगन्धवे जत्तञ्जत्परादानं चत्पूर्धञ्जाश्च दक्षिणाः तदनिर्वैश्वकर्मणः स्वदेवे पुनो दधत चत्रधारा अनपेता मधुर्घृतस्य च जाः तदनिर्वैश्वकर्मणः स्वदेवे पुनो दधत अग्निरस्मि जन्मना जातवेदा घृतं मे चक्षुरमृतम् आसन् अर्घस्त्रिधातुरजसोऽभिमानो जस्रो जन्मो हविरस्मि नाम ऋक्षो नामास्मि जजुर्गुकि नामास्मि सामानि नामास्मि जे अनयः पञ्चजन्या अस्यां पृथिव्यामधीते कामसि त्वं तमः प्रणो जीवा त्वमे सुभाद्रज्ञाय शवसे पृतनाकाश्याय च इन्द्रत्वावर्धयामसि सदानुं पुरुः दक्षियन्तमस्तमिन्द्रसम्पिनः पुनारुम् अभिवृतं वर्धमानं वियारुमपादमिन्द्र तपसा च गन्धो विन इन्द्रमृधो जहिनी च दक्षवृतन्यतः जो अस्मावभिदासयतरङ्गमयातमः मृगो न भीमः कुचरो गिरिष्ठाः परावत आजगन्धा परस्याः श्रीरघुसघोषाय पविमिन्द्रदिमं विशत्रून्धा कीर्तिभेदो नुदस्म वैश्वानरो न ऊतय आप्रयातु परावतः अग्निर्नः सुष्ठुतिरूप पृष्ठो दिवि पृष्ठो अग्निः पृथिव्या पृष्ठो विश्वावोकधीरा विवेश वैश्वानरः सहसा पृष्ठो अग्निः स नो दिवा सरिगस्पातु नक्तम् अश्यामतङ्गामग्ने तवोति अश्यामरैरुदैवा सुरीरम् अश्यामपाजमभिवाजयन्तोश्यामद्युम्नमजराजरन्ते पयन्ते अद्य ररिवाहिकाममुत्तानहस्तानमसोपसद्य जलिष्ठेन मनसा चक्षिदेवानस्ते ददा मन्मना विप्रो मेधाम चदग्निरिन्द्रो ब्रह्मदेवो बृहस्पतिः सचेतसो विश्वे देवा जद्यं रावन्तुनः शुभे त्वञ्जलिष्ठदा शुभोन्द्रे पाहि श्रेणुधिगिरः रक्षातो कामुकत्मना हि ॐ स्वाद्वीर्वा स्वादुनादिभ्रान्तिभ्रेण वेदामृतेन मधुमतिं मधुमता सृजामि सग्मो सोमेन सोमो सशिव्यां पचम सरस्वते पचश्वेन्द्राय सुत्राग्ने पचम परितो
सदा सुदग्गो सोमो लभुतमग्गो हवि दधन्वाजो नजो अप्स्वन्तरा सुखावसो मम त्रिभिः वायोः पूतः पवित्रेण प्रत्यङ्गः सोमो अधिद्रुतः इन्द्रस्य द्युजः सखा वायोः पूतः पवित्रेण प्राङ्गः सोमो अधिद्रुतः इन्द्रस्य द्युजः सखा पुनातिथे परिसृतग्गो सोमग्गो सूर्यस्य दुहितापारेण शश्वतातना ब्रह्मक्षरं भवते तेज इन्द्रियगु सूरया सोमः सुतो मदाय शुक्रेण देवदेवताः विप्रगिरसेनान्दं जजमानाय देहि कुविदं गजवमन्तो जवञ्चयथा दान्त्यनुपूर्वं वियूय तिहे हैकाङ्गृणुहि भोजन निजे परे गो नव उकिञ्जन्ते उपयामग्रेहि दोषश्रिभ्यान्त्वा सरस्वत्यैन्द्राय त्वा सुरां न एकतेजो निस्तेजसे त्वा वीर्याय त्वा बलाय त्वा मानाहिवान् देवैतग्गो सदस्कृतं मासग्गो श्रेषादाम्बरमेभ्यो मन्नो सुरात्ममसि शुमिनी सोम एकमामाहि कुसीः स्वाञ्चोनि विशन्ति उपयामग्रहीतो स्याश्विनन्तेद सारस्वतं वीर्यमैन्द्रं बलं एकतेजो निर्मोदाय त्वा नन्दाय त्वा महसे त्वा तेजोऽसि तेजो मयि देहि वीर्यमसि वीर्यं मयि देहि बलमसि बलं मयि देहि शोचोऽस्योचो मयि देहि मन्युरसि मन्युं मयि देहि सहोऽसि सहो मयि देहि जाव्याघ्रं विभूजिको भौप्रेकञ्च रक्षति शेनं पतत्रिणकुसिकुहकु सेमं पात्वकुहसः जतापि वेगमातरं पुत्रः प्रमुदितो दयन्न एतत्तदग्रे अनृणो भवाम्यहतौ पितरौ मया सम्प्रजस्तसम्मा भद्रेण प्रेङ्गपि प्रजस्तपि मा पाप्मना प्रेङ्गो देवाजन्यमतन्वत भेगजं विगजाश्विना वाचा सरस्वती विगगीन्द्रायेन्द्रियाणि ददतः दीक्षायै रूपगु शक्तानि प्रायणीयस्य दोग्मानि त्रयस्य रूपगु सोमस्य लाजाः सोमाकुशवो मधु आदिजरूपं मासरं महावीरस्य नग्नहु रूपमुपसदामे तत्तिस्रो रात्रिः सुरासुधा सोमस्य रूपं क्रीतस्य परिषुत्परिगच्छते अश्विभ्यां दुग्धं भेकजमिन्द्रायेन्द्रगु सरस्वत्या आसन्दी रूपगु राजा सन्देभ्येद्यै कुम्भी सुराधानि अन्दर उत्तर वेद्या रूपं कारोत्तरो विकट वेद्या वेदिः समाप्यते बहिर्खा बहिरिन्द्रियं वचूपेन जूप आप्यते प्रमीतो अग्निरग्निना हविर्धानं जलश्विनाग्निद्रञ्जत् सरस्वती इन्द्रायेन्द्रगु संस्कृतं पत्नीशालङ्कारिणपद्यः प्रैखेभिः प्रैखानाप्नोत्याप्रीभिराप्रीर्जन्यस्य प्रयाजेभिरनुयाजान्वकटारेभिराहुतिः पशुभिः पशूनाप्नोति पुरोडाशैर्हविर्मुख्या छन्दोभिः सामिधे निर्जाज्याभिर्वखट्कारान् धानाः कलम्बाः सकवः परिवापः पयोदधि सोमस्य रूपगो हरिक आमिषाभाजिनं मधुधाना सवना सोमस्य शुमः सुरया तेन जिन्मजमानं वदेन सरस्वतीमश्विनाविन्द्रमुनिं जमश्विनानमुक्षेरा सुराधरि सरस्वत्या सुनो इन्द्रियाय दिवन्तगुशुरं मधुमन्तमिन्दुगो सोमद्गु राजानमिह भक्षयामि जतद्ररिक्तगोरसिनः सुतस्य जदिन्द्रो अपि वक्षजीभिः अहञ्जलस्य मनसा शिवेन सोमग्नु राजानमिह भक्षयामि दिव्याः स्वधाभ्यः स्वधा नमः पितामहेभ्यः स्वधा नमः प्रपितामहेभ्यः स्वधाभ्यः स्वधा नमः अक्षन्पितरो नीमदन्तपितरो तीर्थबन्धपितरः पितरः शुन्धर्वं पुनन्तु मा पितरः सौम्यासः पुनन्तु मा पितामहः पुनन्तु प्रपितामहः पवित्रेण शतायुगा पुनन्तु मा पितामहः पुनन्तु प्रपितामहः पवित्रेण शतायुगा विश्वमायुर्यश्वमै कल आयोर्भुगि भवस आसुवर्जमि कञ्चनः आरे बालसर्जुनं पुनन्तु मा देवजनाः पुनन्तु मनसा धियः पुनन्तु विश्वाभूत
पुनीहिमाशुरेण देवदीप्यत अग्ने कृत्वाक्रतूरनुजते पवित्रमच्चिकेणे विदधमन्तरा ब्रह्मदेन पुनातुम पवमानः सो अद्यनः पवित्रेण पिचरे गणिः चापोता स पुनातुम उभाभ्यां देव सवितः पवित्रेण सवेन च मां पुरीः विश्वतः वैश्वदेवी पुनति देव्यागाद्यस्याभिमा भव्यस्तन्वोद्भीतवृष्टाः प्रयामदन्तः सदमादेव परिकुश्यामपदयो रहीनां भजेतनः समनसः पितरो जवराज्ये ते काल्लोकः स्वधा नमो जन्यो देवे कुकल्पदाम्माजे समानाः समनसो जीवा जीवे कुमामकाः ते काकुशीर्महि कल्पदामस्मिन् लोके शतघ्नु समाः देशेति अशेणवं विदेनां महन् देवानामुदमत्यानां ताभ्यामिदं विश्वमेजत्समे निजदन्तरा पितरं मातरं च इदगुहविः प्रजननं मे असुरशवीरकु सर्वगणकुस्वसहे आत्मसनि प्रजासनि पशुसनि लोकसन्यभयसनि अग्निः प्रजां बहुलां मे करोद्वन्नं वयोरेतो अस्मासु दत्त उदीरतामवरत्पला सन्मध्यमाः पितरः सौम्यासः असुञ्ज ईयुरवृकारिरन्यास्ते नो वन्तु पितरो अवेभो अङ्गिरसो नः पितरो नवग्वा अथर्वाणो भेगवः सौम्यासः देखाम्बरभो सुमतौ जज्ञियानामभिभद्रे सौ मनसे स्याम जेनः पूर्वे पितरः सौम्यासो नूहिरे सोमपीठं वसिष्ठाः ते विजमः सगोररानो अभिकुक्षुषन्नुषद्भिः प्रतिकाममत्वगो सोमप्रचिगितो मणिकात्वगो प्रविष्टमनुनेकि बन्धं मातो प्रणीदितरो न इन्दो देवे तुरत्नमभजन्तधीराः त्वयाहिनः पितरः सोमपूर्वे कर्माणि चक्रुः पवमानधीराः पन्वन्दवातः परिधीव्रकोर्णवीरे विरश्वैर्मघवा भवाना त्वगो सोममिन्द्रभिः संविधानो नुद्या वा पृथिवी आततं तस्मै त इन्दो हविखाभिधेव परकुश्यामपदयो रयिणां मा बर्हि कदा पितर उद्यभागिमावो अव्याचणे माजुकद्वं त आगता वसा शन्तमेनाच्छानः सञ्चोररवो दधात आहं विधें सुविदभ्राम् अविच्छिन्नपातं च विगमनं च विष्णो बर्हि कदोजे स्वदया सुतस्य भजन्त विद्वस्त इहा गविष्ठाः उपहूताः सुतनः सौम्यासो बर्हि कुनिधि कुप्रिये भूत आगमन्तु त यश्रुवन् पदिब्रुवन्तु देवन् तस्मान्न आयन्तु नः पितरः सौम्यासो गृह्वात्ताः पतिभिर्देवयानैः अस्मिन् यज्ञे स्वधयामदन्तो धिब्रुवन्तु देवन् तस्मान् अगृह्वात्ताः पितर एहगच्छत सदाः सदाः सदत सुप्रणीतयः अताः विकुकिप्रयत निपरेख्यतारैगो सर्ववीरन्तदातनो जे अग्निह्वात्ता जे अनग्निह्वात्ता मध्ये दिवः स्वदयामादयन्ते तेभ्यः स्वरान् सुनीतिमेतां यथा वसन्तं भङ्गपयाधि अग्निह्वात्ता ऋतुमतो हवामहे नाराशकुंसे सोमपीठं च आशो तेनो विप्रासः सुहवा भवन्तु पयकुश्यामपदयो रयिणाम् आच्छाजानुदक्षिणतो निगद्ये पञ्चज्ञमभिगृणी विश्वे माहिकोशिषवितरः केन छिन्नो जगआगः पुरिकथा कराम आसीनासो अरुणीनाम् उपस्थे रयेन्द्रगला शुभे मध्याय पुत्रेभ्यः पितरस्तस्य प्रस्वाः प्रयच्छत इहोर्जन् दधात च मग्ने पक्यवाहन कञ्चिन्मन्यसे रहिं तन्नो गीर्भिः श्रवज्जन् देवतापनयाजुषं जो अहि कव्यवाहनः पितरेण्यक्षत्रेता वृथा प्रेदुहव्यानि भोचति देवेभ्यश्च विदेभ्यः त्वमग्न ईडितः कव्यवाहन वाढव्यानि सुरभि निगृद्वीराधाः पितृभ्यः
यः स्वदया ते अक्षन्नतिर्वन्दे वक्रयता हविकुखी चे चे हवितरो चे चने हजां शपिर्मजां उचन प्रविमत्वं वेत्थलति ते जातवेदाः स्वधागृजज्ञु सुकृतञ्जुगस्व इदं विद्रेभ्यो नमो स्मर्यते पूर्वासो ज उपरास इयु जे पार्थिवे रजस्या निगता जे वानुनको सुरेजना सुभिक्षु अधा जधानः पितरः परासः प्रज्ञासो अग्नरितमा शुभानः शुचिदयन्ति इति मुक्तशासः क्षामा भिन्दन्तो अरुणिरपब्रह्म उषन्तस्त्वानि धीमशुषन्तः सविधीमहि उषन्नुषद आवह पितॄन् विघ्ने तवि अपाम्भेनेन नमुचेः शिर इन्द्रो दवदयः विश्वाजदजय स्पृधः सोमो राजा मृदगुसुत ऋजिघेनाजहन् मृत्युम्नो हृदेन सत्यमिन्द्रियं विपालकोशुरमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु अभ्यः क्षीरं यगिवकृङ्गाङ्गिरसोधिया हृदेन सत्यमिन्द्रियं विपालकोशुरमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु सोममद्योऽप्यपिबच्छन्दसा अग्नुसः शुचिकरो हृदेन सत्यमिन्द्रियं विपालकोशुरमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु अन्नात् परिश्रुतो रसं ब्रह्मणाभ्यपिबश्रवणः सोमं प्रजापतिः हृदेन सत्यमिन्द्रियं विपालकोशुरमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु रेतो मूत्रं विजहाति योनिं प्रविशतीन्द्रियं वा गर्भोजरायुना मृतपुल्बञ्जहाति जन्मना हृदेन सत्यमिन्द्रियं विपालकोशुरमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु दृष्ट्वा रूपेभ्यः करोत्सत्या हृदे प्रजापति अश्रद्धा मृदे दधात् श्रद्धा कुसत्ये प्रजापति हृदेन सत्यमिन्द्रियं विपालकोशुरमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु वेदेन रूपेभ्यः पिबत्सुता सुतौ प्रजापति हृदेन सत्यमिन्द्रियं विपालकोशुरमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु दृष्ट्वा परिश्रुतो रसगुरुशुक्रेण शुक्रं व्यपिबद्वयः सोमं प्रजापतिः हृदेन सत्यमिन्द्रियं विपालकोशुरमन्दस इन्द्रसेन्द्रियमिदं पयोमृतं मधु शिरसेन तन्द्रं मनसा मणिगिन पूर्णा सूत्रेण कवयोभयन्ति अश्विनार्यगु सविता सरस्वतीन्द्रस्वरूपं वरुणो विगचन् तदस्य रूपममृतगु शचीविश्रोददेवताः सकूरदानाः सोमानि शम्भैर्बहुधा नतोग्मविस्पगस्य मार्गुसमभवन्नलाजाः तदश्विनाभिकजारुतवर्तनी सरस्वती पयति पेशो अन्तरं वासिवचानं मासरैः कारोदरेण ददतो गवान्वचि सरस्वती मनसा भेषलं वसुना सत्याभ्यां पयति दर्शनं बभुः रसं परिश्रुता नरोहितं नग्नबुद्धिरस्तसरन्नभ्येम पयसा शुक्रममृतं चरित्रगुरुसुरया मूत्राज्जनयन्तरेतः अपामतिं दुर्मतिं बाधमाना उवध्यं बाधगुं सभवन् वधाराद इन्द्रः सुद्रामा हृदयेन सत्यं पुरोडाशेन सविता चजान जगृत्क्रोमानं वरुणो विगच्छन्मदस्ने वायव्यैर्नमिनाति पितम् आन्द्राणि स्थालिर्मधुबिन्वमाना गुदाः पात्राणि सुदुघानधेनु शेनस्य पत्रन्न प्लीहा शचीभिरासन्दीनाभिरुदरन्नमादा कुम्भोपरिष्टुजनिता शचीभिर्जस्मिन्नर्वे जोन्याङ्गर्भो अन्ता लाशव्यक्तः शतधारौत्सोद्धुरेण कुम्भी स्वधां द्रेभ्यः मुखग्नु सदस्य शिर इत्सतेन जुभा पवित्रमश्विना सन् सरस्वती चपन्न पायुर्भिकस्य पानो वस्तिर्न शेपो हरसातरस्वी अश्वेभ्यां चक्षुरमृतं ग्रहाभ्यां चागे न तेजो हविकाश्रितेन पश्वानि गोधूमैः कुवलैरुतानि पेशो न शुक्रमसिदं वसादे हरिर्नमेको न सिद्धिर्जाय प्राणस्य बन्धा अमृतो ग्रहाभ्यां सरस्वत्युपवागैर्भ्यानन्दस्यानि वरेर्वधरैर्जजान इन्द्रस्य रूपमृगभो बलाय कर्णाभ्याः कुशोत्तममृतं ग्रहाभ्यां
जवान बले ब्रुविकेसरादिकर्कन्धुजने मधुसारगं मुखात् आत्मन्नुपस्थेन प्रेकस्य लोममुखे श्मश्रूनिरव्याघ्रलोम केशानशीरे कन्यशस्त्रे श्रियैशिखासिगुहस्य लोमद्विहिरिन्द्रियाणि अङ्गान्यात्मन्विकजातरश्विनात्मानमङ्गैः समधात् सरस्वती इन्द्रस्य रूपगुषलमानमायुष्चन्द्रेण ज्योतिरमृतं दधाना सरस्वती जोन्याङ्गभवन्तर्श्विभ्यां पत्नी सुभृतं विवति अपाकुरसेन करुणो न साम्नेन्द्रकुश्रियै जनयन् अप्सुराज तेजः पशूना गुहविरिन्द्रियावत्परिश्रुता पयसा सारगं मधु अश्विभ्यां दुग्धं विकजा सरस्वत्या सुता सुताभ्यामृता सोम इन्दुः हरिः ॐ क्षरस्य योनिः विनोद ने फोन कर अभी 3 लोगों का ज्यादा कुछ नहीं चलो ज्यादा स्पीड से नहीं बोलो खादी का है ना घनश्याम खादी का है ना ये मोरी होता है क्या ये कॉटन है कॉटन है खादी नहीं नहीं वही खादी का होती है ना वो ये होता है बेकार है अधिक મહિનામાં ગુરુજીને ઘરે જવાનું સાથે हम गया था ना एक बार अधिक ખોરાક નવું કે નહીં भोजन करिएगा क्या वजन थोड़ी किया हमारे यार ये भोजन ये उस दिन पर खाया है इतना ही दो जगह पे खाना था हम आपके यहाँ आते तो कितना लगाती दुकान ये वो दिन हम रवि के साथ आया तो वो दिन हमको यहाँ खीर बनाया था हम लोगों ने खाया हमारे यहाँ उतना नहीं है जो है तो वो तो पेट भर लेना चाहिए इतना इतना वो दूसरा यजमान के साथ आया था ना तो उसका भी खाना था अगर कोई चाह हो गया ना હા ये अब तो याद ही नहीं रहती गुरु जी હા બસ इतना याद सबको ऐसा મને 4 વાગે 4 વાગે ગુરુજી કે बात करके थोड़ा चालू कर दिया याद करना पड़ता है पेट से पकड़ याद करके भी भूल जाता है 4 वागे इसको याद रखना 3-4 घंटा हो खाने का बासमती क्यों हेलो बासमती ले आओ ये टमाटर ले आओ अभी उनका बस वो खाओगे सब और वो खा लो आधा दवा
किया कि बाद में इसको क्या बोलते नहीं नहीं जो लगाया ये पॉलिस्टिक है वैसे है इसको ये बोलते हैं ग्लोसी सीट बोलते हैं कुछ 850 रुपये का एक सीट है प्रीमियम जो आपने उसके ऊपर चढ़ता है ना बिल्कुल सादा रहता है उसके ऊपर चढ़ता है ऐसे फिर ऐसा होता है इसमें वो लगा के चलो डायरेक्ट और कंपनी वाला है मुझे गर्मी उत्तर प्रदेश से आए हैं अच्छा बीओपी नहीं लगा आपको और फिर कैसे हो हॉल में कैसे लगा उत्तर प्रदेश अच्छा टीवी यूनिट बना बीओपी ऐसा हो गया होगा पूरा हॉल में फोटो देखो अरे यार आप मोबाइल आप बोला हम समझाओ बोला नहीं गुरु जी ने आप बोले 4 बजे समझो क्या करते हो हाँ माइंड जो ना ले वो कौन सा तो मुझे नहीं हाँ ये लोगों को नहीं पता ना ये कहीं बोला हम दोस्तों को दो आदत तो फोन लगाइए 5 मिनट बाद अच्छे तो કાકા એજી કર લો आनंद के लोग बोला એનું કે हाँ सच है ઓર બીજો છે बस આને કર લો हाँ गाड़ी ना